ഹലോ ഫ്രണ്ട്സ്, ഇന്ന് ശ്രീകൃഷ്ണ ഭഗവാൻ അർജുനന് ഉപദേശിച്ചു കൊടുത്ത മഹാഭാരതത്തിലെ ഈ ദുർഗാ സ്തോത്രം എന്താണെന്ന് നോക്കാം. മഹാഭാരത യുദ്ധം ആരംഭിക്കുന്നതിന് മുമ്പ് യുദ്ധത്തിൽ വിജയിക്കാനായി ദുർഗാദേവിയെ പ്രാർത്ഥിക്കാൻ ഭഗവാൻ കൃഷ്ണൻ അർജുനനോട് ഉപദേശിക്കുന്നതാണ് ഈ സ്തോത്രം. ജീവിതത്തിലെ തടസ്സങ്ങൾ മാറിക്കിട്ടാൻ ദുർഗാദേവിയെ ആരാധിക്കുന്നത് വളരെ ഫലപ്രദമാണ്. ഈ സ്തോത്രത്തിൽ സംപ്രീതയായ ദേവി പ്രത്യക്ഷയായി അർജുനന് ജയമുണ്ടാകുവാനുള്ള അനുഗ്രഹം നൽകി. ദിവസവും ഈ സ്തോത്രം കീർത്തിക്കുന്ന ഒരാൾക്ക് ജീവിതത്തിലെ തടസ്സമെല്ലാം മാറിക്കിട്ടുന്നു. നമസ്തേ സിദ്ധസേനാനി ആര്യേ മന്ദരവാസിനി കുമാരി കാളി കാപാലി കപിലേ കൃഷ്ണപിംഗലേ ഭദ്രകാളി നമസ്തുഭ്യം മഹാകാളി നമോസ്തുതേ ചണ്ഡി ചണ്ഡേ നമസ്തുഭ്യം താരിണീ വരവർണിനി കാത്യായനി മഹാഭാഗേ കരാളി വിജയേ ജയേ ശിഖിപിഞ്ചധ്വജധരേ നാനാഭരണഭൂഷിതേ അട്ടശൂലപ്രഹരണേ ഖഡ്ഗഖേടകധാരിണി ഗോപേന്ദ്രസ്യാനുജേ ജ്യേഷ്ഠേ നന്ദഗോപകുലോദ്ഭവേ महिषासृक्प्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेऽस्तु रणप्रिये। उमे शाकम्भरी श्वेते कृष्णे कैडभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकडगचैत्येषु नित्यं सन्निहितालये। त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारः चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वं प्रसादात् ऋणाचिरे। कान्तारभयदुर्गेषु भक्तानामलयेषु च नित्यं वाससि पाताले युद्धे जयसि दानवान्। त्वं जृम्भिणी मोहिनी च माया ह्रीश्रीस्तदैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिपुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिर्मदां सङ्ख्ये वीक्ष्यसे सिद्धचारणैः। स्वाहाकारः तथा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। सुदासी त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वं प्रसादात् ऋणाचिरे। श्रीदुर्गादेवी।